गणेशपुराणं क्रीडाखण्ड सप्तषष्टितमोऽध्यायः। अस्त्रयुद्धम्। कवच सत्तज्ञात्वा महाश्चर्यं चकार निज चेतसि। ततो विनायकक्रोधात् सिंहारूढो रणोत्सुकः। स्वगर्जितेन च तदा गर्जयन् गगनं दिशः। कम्पयन् सर्वलोकानां मनांसि पर्वतानपि। ययो वेगेन महता देवान्तकसमीपतः। प्रहस्य तमोवाचाथ दैत्यो देवान्तकस्तदा। दैत्योवाच कथं यात शुष्कतालोर्नवनीताधनक्षमः। युद्धाय बालनस्थेयं गच्छ मोत्तुस्तनं पिब। आदित्य कश्यपाज्जातः कथं मूढत्वमागतः। यतो देवान्तकेनाद्य योद्धुमिच्छसि बालक। कालोऽपि भेति मां दृष्ट्वा वृथा त्वं मर्तुमिच्छसि। अतिकोमलगात्रत्वात् ग्रासमात्रं भविष्यसि। कवच इति दैत्यवच श्रुत्वा क्रोधसंरक्तलोचनः। विनायकप्रहस्यः वमन्वक्त्रधुताशनम्। देवोवाच क्षिभोऽसि मद्यपानेन प्रायो वा सन्निपातवान्। असम्बद्धं युक्तिहीनं वल्गसे मूढभावतः। वह्निर्दहते सर्वं ये लघुर्वायो समीरितः। त्वद्वाक्यनुन्नस्त्वां हन्यां दैत्यधमन बुध्यसे। इदानीं त्यज बुद्धिं तां नान्तको विद्यते मम। त्वदर्थमवतीर्णोऽहं ब्रह्मभूत सनातनः। स्थाणोर्वरस्य गर्वेण कृतं ते सर्वपीडिनम्। अवधिं तस्य सम्प्राप्तं बुद्धिहीनेन बुध्यसे। त्रैलोक्यपीडया पापं यज्जातं दुर्मते। अलं ते कथनेनाद्य दर्शयस्व स्वपौरुषम्। शक्तिपायोर्विनिर्गत्य को त्वा वक्त्रं प्रदर्शयेत्। सहस्व प्रहरस्वाद्य यदि युद्धं त्वमिच्छसि। शोभाविनं मृत्युमद्य मूढभावात् त्वमिच्छसि। कवच एवमाभाष्य तं दैत्यं सज्यं चक्रे धनुप्रभुः। नरान्तकगतिं तस्य दातुमिच्छन् विनायकः। टनत्कारेण धनुषश्चकम्पे भुवनत्रयम्। आकर्णं ज्यामथाकृष्य बाणं दैत्ये ससर्जः। दैत्येन शतधा भिन्नः स बाणपतितो भुवि। ततो दैत्यो धनुस्सज्जं कृत्वा चिक्षेप सायकान्। धनुषस्तस्य षड्वेन विनेदु पर्वतादिशः।
हुङ्कारेण च तान् बाणान् पातयामास विघ्नराट् पुनर्विनायको बाणान् भुवं चिक्षेप दैत्यपि एकेन मुक्कुटं तस्य शरेण कर्णकुण्डले भूमौ न्यपातयद्देवो बाहू द्वाभ्यां बिभेद च ललाटं सायकेनैव ततो दैत्यो रुषान्वितः चचर्वदन्तान् नेत्रे च विस्फार्यान् यां शरान् बहून् छादयन् गगनं काष्ठा विससर्ज विनायकम् निरास्यैं केन बाणेन खमद्येतान् विनायकः स्वयं चक्रे मण्डपं स क्षणाद् बाणमयं विभुः अन्धकारे घोरतरे युयुधात्ते परस्परम् शरवृष्ट्या बाणवृष्टिं निजघ्नतु रोषान्वितौ शतशस्तो निराकृत्य बाणवृष्टेवुभावपि ततो दैत्यो महामन्त्रं जप्त्वाष्टशतसङ्ख्यया मन्त्रयामास तेनाशो वारणास्त्रेण सायकम् तत्याजाथ प्रादुरासन् वारणाकोटिशस्ततः चतुर्दन्तगिरिनिभा मेरुमन्दरचूर्णिनः येषामदवः नद्यः प्रादुरासन् समन्ततः येषां बृंहितमात्रेण नादितं भुवनत्रयम् यथा यथा धनानां वर्षासु जितेन महामुने यथा यथा धनानां वर्षासु जितेन महामुने नाशयामासुरनिशं देवसैन्यानि ते गजाः धावतां पृष्ठलग्नास्ते गजायान्ति दिशो दश पादाघातैश्च हस्तैश्च दन्ताग्रैर्विघारतिनः सेनाया कदनं दृष्ट्वा सिंहास्त्रं प्राक्षिपद्विभुः ततः सिंहा प्रादुरासन् शतशोऽथ तेषां गर्जितशब्देन गजा निपतितः भुवि सिंहाविधारयामासुर्गजगण्डस्थलानि ते सिंहनादैर्बृंहितैश्च दैत्यशब्दैरनेकशः त्रैलोक्यं कम्पितम् अभूत् देवाः सर्वे विसिस्मिरे ओड्डीय सिंहास्ते गजकुम्भेषु पेतिरे एवं ते निगता सर्वे करिणः सिंहसञ्चयैः विरेजोरिन्द्रनिहता वज्रणेव महीधराः ततः सिंहाययोर्दैत्यान् भक्षयन्तो दिशो दश निहते सर्वसैन्ये तु चित्तमापसुरान्तकः अयं बालोऽपि बलवान् दृश्यते कश्यपात्मजः इदानीं दर्शयिष्येऽस्य यमस्य सदनं ध्रुवम् एवमुक्त्वा पुनर्बाणं मन्त्रयामास दैत्यराट् योजयामास धनुषि शार्दूलप्रसवं तदा आकर्णधनुराकृष्य मुमोच देववाहिनीम् बाणस्य च ययो शीघ्रं
नादयन् गगनं दिशः यत्पुङ्कवायुना भग्ना निपेतुर्वृक्षसञ्चयाः प्रादुरासन्ननेकाश्च ततः शार्दूलसञ्चयाः सिंहास्ते भक्षयामासु सिंहास्तेऽन्तरितास्ततः सिंहास्ते भक्षयामासु सिंहास्तेऽन्तरितास्ततः इति श्रीगणेशपुराणे क्रीडाखण्डे अस्त्रयुद्धं नाम 67तमोऽध्यायः।